दशकं 19 प्रचेतसां कथा। पृतोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हिर्युवतौ शतधृतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुःशुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा तीर्थमिदं समागतो भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरप्रचेतसाम् उपादिशत् भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीश्रियान् बभूव कालो ध्रुववर्णशीघ्रतः तपोभिरेषामतिमात्रवद्भिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां ग्रहयातनारदप्रदर्शितात्मा भवतात्मतां ययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमागापतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितत्युदिः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रचेतसां तावदयाचतामपि त्वमेव कारुण्यभरात् वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तक्षणाच्च मां प्रयास्यते ते न्यगदो मुदेवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेदसो नारदलब्धया दिया अवापुरानन्दपदं तथाविदः त्वमीश वातालयनाथ पाहि मां नमः पार्वतीपतये हर हर महादेव सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायणाखिलगुरु भगवन्नमस्ते।